ओम श्री गुरुभ्यो नमः। हरि ओम। प्रारभोभ्यः दूतम् एव वाचम् इष्ये उपस्थिरे श्वेतारीं धेनुम् ईळे ये वातजूताः तरणिभिः एवैः परेद्यां सद्यः अपसः बभूवुः यदा अरम् अक्रन् रभवः पितृभ्यां परिविष्टिवेषणादंसनाभिः आत् इत देवानाम् उपसख्यम् आजन् धीरा सह पुष्टिम् अवहन् वनायै पुनः ये चक्रुः पितर आजुवारासन आजूपा इव चरणाशजाना ते वाजाः वे भवारिभुः इन्द्रपन्तः मधुप्सरसः नः अवन्तु यज्ञं यत् संवत्सं प्रभवाः गां रक्षन् यत् संवत्सं प्रभवाः माः अपिंशन् यत् संवत्सम् अभारन् भासः अस्याः ताभिः शमीभिः अमृतत्वम् आशुः ज्येष्ठः आह तमसा द्वाकर इति कनीजान् त्रेन् कर्णवाम इति आह कनिष्ठः आह चतुरः कर इति त्वष्टा रभवः तत् पणयते वचः वः सत्यम् ऊचुः नरः एव हि चक्रुः अनुस्वधां प्रभवः जग्मुः एतां वेभ्राजमानान् चमसान् हा इव अवेनत् त्वष्टा चतुरः चतुष्वान् द्वादशद्यून् यत् अगोह्यस्य आतिथ्येर्णं रभवः सन्तः स्वक्षेत्र अकृण्वन् अनागन्त सिन्धून् धन्वा अतिष्ठन् ओषाधेः निम्नम् आपाः रथं ये चक्रुः सुव्रतं नरस्थां ये धेनुं विश्वज्वं विश्वरूपां ते आतक्षन्तु रभवः रियं हासु अपासः अपासः हस्ताः अपाः हि येषाम् अजूषन्त देवाः अभिकृत्वा मनसा दीध्यानाः वाजाः देवानाम् अभवते सुकर्म इन्द्रस्य ऋभुक्षाः वरुणस्य वे भुवः ये हरि इति मेधिका युक्ता मदन्तः इन्द्राय चक्रुः सुइदाय अश्वः ते राजः पोषं द्रवीणानि अस्मि इति धत्तार्भवः क्षेमयन्तः न मित्रम् इदा अह्नाः पीतिम् उत वहामदं धो न ऋते श्रान्तस्य सख्याय देवाः ते नूनम् अस्मि इति ऋभवः वसूनि तृतीये अस्मिन् सवाने च धाता ऋभुः वे भुवः वाजाः इन्द्रः नः अच्छा इमं यज्ञं रत्नधेजा उपजात इदा हि भाधिषणा देवी अह्नाम् अधात् प्रीतिं सम्मदाः अग्मतः विदानासः जन्मानः वाजरत्ना उत ऋतुभिः ऋभवः मादयद्धं सम्भामदाः अग्मत सम्पुरं देह वीरम् अस्मीति ऋजिम् आईर्यद्धम् अयं वहायज्ञः ऋभवः अकारीजम् आमनुष्वत् प्रद्यवः दधिध्वे प्रवः अच्छा जुषानासः स्थू अभूत विश्वे अग्रिजा उत वाजाः अभूत् उङिति वः विधते रत्नधेजम् इदा नरः दाशुषे मर्त्याय पिबात वाजाः ऋभवः ददे वहामहि तृतीयं सवानं मदाय वाजाः जात उप नः ऋभुक्षाः महः नरः द्रवेण सह गृणानाः वः पीतजाः अभिपित्वे अह्नाम् इमाः अस्तं नवस्वः इव ग्मन् नपातः शवसः जातन उप इमं यज्ञं नमसा हूयमानाः स जोषासः सूरजः यस्य च स्थमध्वाः पातरत्नधाः इन्द्रपन्तः स जोषाः इन्द्रवरुणेन सोमं स जोषाः पाहि गिर्वणः मरुतभिः अग्रे पाभिः ऋतुपाभिः स जोषाः ज्ञाः पत्नीभिः रत्नधाभिः स जोषाः स जोषासः आदित्यैः मादयध्वं स जोषासः ऋभवः पर्वतेभिः स जोषासः दैव्येन सवित्रा स जोषासः सन्धुभिः रत्नधेभिः ये अश्विना ये पितरा ये ऊती धेनुं ततक्षुः ऋभवः ये अश्वा ये अंसत्रा ये ऋधाक रोदासी इति ये विभवः नरः अपत्यानि चक्रुः ये गोपन्तं वाजपन्तं सुवीरं मृगं तथ वसुपन्तं परोक्षं ते अग्रे पाः ऋभवः मन्दसानाः अस्मि इति तत् ये च रातिं गृह्णन्ति न अप अभूत न वः अतीतृषाम अनिः शस्ताः ऋभवः यज्ञे अस्मिन् सम् इन्द्रेण मदथ सं ऋतुभिः सम्राजभिः रत्नधेजाय देवाः इह उपजात शवसः नपातः सौधन्वनाः ऋभवः मा अपाभूत अस्मिन् हि वः सवने रत्नधेजं गमन्तु इन्द्रम् अनुपहामदासः
आगन्नेर्भूनां यः रत्नध्येयम् अभूत् सोमस्य सूतस्य पीतिः सुकृत्यजा यते सु अपस्यजा च एकं चक्र चमसं चतुर्धा विअकृणोत चमसं चतुर्धा सखे विशिक्षा इति अब्रवीत अथ ऐतवाजाः अमृतस्य पन्थां गणं देवानां नृपवः हस्ताः किं मजाः स्मित चमसः एषः आसायं काव्येन चतुरः विचक्र अथ सुनुध्वं सवानं मदाय पातरपवः मथूनः सौम्यस्य शच्च अकृत पितराजवाना शच्च अकृत चमसं देवपानं शच्च हरि इति धनुत्तरौ अतुष्ट इन्द्रवाहौर्भवः वाजरत्ना यः वः सुनोति अभिपित्वे अह्नां तीव्रं वाजा सह सवानं मदाय तस्मै रजिं ऋभवः सर्ववीरम् आतक्षत वृषणः मन्दसानाः प्रातरिति सुतम् अपि बः हरि अश्वमाध्यं दिनं सवानं केवलं ते संरभुभिः पिबस्व रत्नधेभिः सखीन् यान् इन्द्रचकृषे सुकृत्या ये देवासः अभावत सुकृत्या श्येनाः इव इत अधिदिवि निषेद ते रत्नं धात शवसः नपातः सौधन्वनाः अभावत अमृतासः यत् तृतीयं सवानं रत्नध्वजं कृणुध्वं अपस्या हस्ताः तत् रभवः परिसिक्तं वः एतत् सम्मदेभिः इन्द्रियेभिः पिबुद्धम् उक्थ्याः रथः चक्रः परिवर्तते रजाः महत् तत् वः देव्यस्य प्रवाचानं द्यां रभवः पृथिवीं यत् च पश्चाथ सुचेता सह अव्यक्वरन्तं मनसः परिध्यजा तान् उङ्गिति नु अस्य सवानस्य पीतजे वः वाजाः रभवः वेदगामसि तत् वः वाजाः रभवः प्रवाचनं देवेषु वः अभवत् महेत्तनं जिव्री इति यत् सन्ता पितरा सनाजुरा पुनः युवा नाचरथा जातक्षाथ एकं द्विचक्रचमसं चतुः वयं निःचरमाणः गाम् अरिणीतधीतिभिः अथ देवेषु अमृतत्वम् आनश सृष्टिवाजाः रभवः तत् वः उक्थिं रभुतः रजिः प्रथमश्रावः तमः वाजश्रुता सहायम् अजीजनन् नरः विभ्वतुष्टः विदधेषु प्रवाच्याः यं देवासः अवाथ सः विचर्षिणिः सः वाजी अर्वा सः ऋषिः वचस्सिदा सः शूराः अस्ता प्रतानासु दुस्तराः सः राजः पोषं सः वीर्यं तथेयं वाजाः विभवाः यम् आवीषुः श्रेष्ठं वः पेशाः अधीधादिदर्शतं स्तोमाः वाजाः रभवः तं जुजुष्टन धीराः सह हि स्थकवयाः विपहचिताः तान् वः येन ब्रह्मणा आवेदयामसि यूयम् अस्मभ्यं धीर्णाभ्यः परि विद्वांसः विश्वानर्याणि भोजना युग्मन्तं वाजं वृषष्टुष्मम् उत्तमम् आनः रजं रभवः तक्षत आवजाः यः प्राजां यः रयं रुरानाः यः श्रवः वीरवात् तक्षत नः येन वजं चितयेम अति अन्यान् तं वाजं चित्रं रभवः ददनः उपनः वाजाः अद्धनं ऋभुक्षाः देवाः यातपथिभिः देवजानीः यथा यज्ञं मनुषः वीक्षु आसु दधिध्वे रण्वाः सुदिनेषु अह्नां ते वः हृदय मनसे सन्तु यज्ञाः जुष्टाः सह अद्य कृतनिर्णिजः घो प्रवः सुतासः हरयन्त पूर्णाः कृत्वे दक्षाज हर्षयन्त पीताः त्रिउदायं देवहितं यथा वः स्तोमः वाजाः रभवः तदेवः जुह्वे मनुष्वत् परासु ऋभुक्षणः ददेवः देवहितं यथा वः स्तोमः वाजाः ऋभुक्षणः तदेवः जुह्वे मनुष्वत् उपारासु विक्षु युष्मे इति स च बृहत् दीवेषु सोमं पीवाः अश्वाः शुचित् रथाः हि भूत अजः क्षिप्राः वाजिनः सुनिष्काः इन्द्रस्य सूनो इति शवसः नपातः अनुवः चेति अग्रिजं मदाय रभुं ऋभुक्षणः रयं वाजे वाजिन्तामम् इजम् इन्द्रस्वन्तं हवामहे सदा सातामम् अश्विनं सः इत ऋभवः यम् अवाथ यूनम् इन्द्राः च मृत्युं सः धीभिः अस्तु सनीता मेधसा ता सः अर्वाता वेनः वाजाः ऋभुक्षणः पथः चितनजष्टावे अस्मभ्यं सूरजः स्तुताः विश्वाः आशाः तरीषिणी तं नः वाजाः ऋभुक्षणः इन्द्रानासत्यारयं सम् अश्वं तृषणेभ्यः आपुरुषस्तमखत्ताय उतो इति हि वां दात्रा सन्ते पूर्वाया पूर्वभ्यः त्रसदस्योः नितोषे क्षेत्र सां ददथुः उर्वरा सां घनं दस्युभ्यः अभिभूतिम् उग्रं
उत वाजिनं पुरुणिः सिद्धानं दधे क्राम् उङिति ददथो विश्वकृष्टिं ऋजिप्यं श्येनं पृषुताप्सुम् आशुं चरकृत्यं रजः दर्पतिं दाशूरं यं सीम् अनु प्रभता इव द्रवन्तं विश्वाः पूरुहो मदाति हर्षामाणः पटभेगध्यन्तं मेधयुं न शूरं रथतुरं वातम् इव धजन्तं यः स्म आरुन्धानः गभ्यः समत्सोसनुत्तरः तराति गोषो गच्छन् आभिः ऋजीकः विदथा चिक्यात् तिरः अरतिं परि आपाः आयोः उत स्म येन वस्त्रमथिं न तायुम् अनुक्रोशन्ति क्षितयाः फरेषु नीचा अजामानं यसूरिं न श्येनं श्रवाः च अच्छा पशुमत् च यूथम् उत स्म आसो प्रथमः सरिष्यन् निवेवेति श्रेणिभिरथानां सृजं कृण्वाणः जन्याः न शुभ्वा रेणुं रेरिहत् किरणं ददश्वान् उत स्यः वाजीसहूर्हिरतवा शुश्रूषमाणः तन्वा स्मरजे तुरं गतिषु तुरयन् ऋजिभ्यः अधिभ्रुवोः किरते रेणुं रञ्जन् उत स्म अस्य तन्यतोः इव द्योः ऋघायतः अभियुजः अभिगन्ते यदा सहस्रम् अभीसीम् अजोधीते दुःवर्तुः स्न भवति भीमः रञ्जन् पनयन्ति जनाः ज्योतिं कृष्टे प्रह अभिभूतिम् आशोः उत जेनम् आहुसम् इथेऽपि यन्ताः परादिधे क्राः असरत् सहस्रीः आदिधे क्राः शवासा पञ्चकृष्टिः सूर्यः इव ज्योतिषा अपः तथा न सहस्रसाः शतसाः वाजी अर्वा प्रणक्तो बद्धासम् इमा वचांसि आशुं दधिक्रां तम् उङिति नोस्तवाम दिवः पृथिव्याः उत चर्किराम उच्छन्तीः माम् उषसाः सूदयन्तु अति विश्वानि इतानि प्रशन् महः चर्कर्मि अर्वातः कृतोप्राः दधे क्रावणः पुरवारस्य वृष्णाः यं पौरोभ्यः दीदिवांसं न अग्निं ददधुः मित्रावरुणः ततोरिं यः अश्वस्य दधे क्रावणः अकारीत समिद्धे अग्नौ उषसः विउष्टौ अनागसं तम् अदीतिः कृणोतु सः मित्रेण वरुणेन सजोषाः दधे क्रावणः इषः ऊर्जः महः यत् अमन्महे पुरुतां नाम भद्रम् सस्तय वरुणं मित्रम् अग्निं हवामहे इन्द्रं वज्रबाहुम् इन्द्रम् इव इत उपजय विह्वगन्त एवुत ईराणाः यज्ञम् उपप्रयन्ताः तथे क्राम् उङिति सूदानं मृत्याय ददथुः मित्रावरुणानः अश्वं तथे क्रावणः अकारिशं जिष्णोः अश्वस्य वाजिनः सुरभिनः मुखः करत् प्राणः आयुंषि तारिषत् तथे क्रावणः इत उङिति नो चर्किराम विश्वाः इत माम् उषसः सूदयन्तु अपाम् अग्नेः उषसः सूर्यस्य बृहस्पतेः आङ्गिरसस्य जिष्णोः सत्त्वा भरिषः गोइषः दुवन्यसत् श्रवस्यात् इषः उषसः तुरण्यसत् सत्यः द्रवः द्रवरः पतङ्गरः दधे क्रावा इषम् ऊर्जं स्वः जनत् उत स्म अस्य द्रवतः तुरण्यतः पर्णं न वेः अनुवाते प्रग्रथिनः श्येनस्य इव धृजातः अङ्कसम्परे दधे क्रावणः सह ऊर्जातिरित्रतः उत स्यः वाजी क्षिपणिं तुरण्यति ग्रीवायां बद्धः अपि कक्षे आसने कर्तुं दधे क्राः अनु संतवीत्वते पथाम् अङ्कांसि अनु आपणीफणत् हंसः शुचिसत् वसुः अन्तरिक्षसत् होता वेदिसत् अतिथिः दुरोणसत् नृसत् वरसत् ऋतसत् व्योमसत् अपजाः गोजाः ऋतजाः अद्रिजाः ऋतम् इन्द्रः कः वां वरुणः सुम्नम् आपस्तोमाः हविष्मान् अमृताः न होता यः वां हृदे कृतमान् अस्मत् उक्तः पस्पर्शात् इन्द्रावरुणः नमस्वान् इन्द्राः यः वरुणा चक्रे आपि इति देवो मर्ताः सख्याज प्रियस्वान् सः हन्ते वृत्रासम् इथेषु शत्रून् अवहभिः वापहतभिः सः प्रशृण्वे इन्द्राः रत्नं वरुणाध्यष्ठा इत्था नृभ्यः शशमानेभ्यः ता यदि सखाजा सख्याजा सोमीः सुतेभिः सुप्रयसा मादिगीते इति इन्द्राजुवं वरुणादिद्युम् अस्मिन् ओजिष्ठम् उग्राणि विशिष्टं वज्रं यः नहादो एवः प्रकृतिः दभीतिः तस्मिन् विमाथाम् अभिभूति ओजः भूतम् अस्याः धियः प्रेतारा वृषभा इव धेनोः सा नहादुहीयत् जवासा इव गद्वे सहस्रधारा पयासा मही गौः तोके हिते तनाजे उर्वरासो सूराः दृशीके वृषाणः च पुंस्य इन्द्राणः अत्र वरुणा स्याताम् अवहभिः तस्मा परितक्म्यायां युवाम् इत हि अवासे पूर्व्याज परे प्रभूति इति प्रभूति गोइषः स्वापि इति सुआपि वृणीमहे सख्याज प्रजाज शूरा मंहिष्ठा पितरा इव शम्भु इति शम्भु
ताः वां धियः अवासे वाजयन्तीः आजिं न जग्मुः युवयुः सुदानु इति सुदानु श्रिजेन गावः उप सोमम् अस्तुः इन्द्रं गिरः वरुणं मे मनीषाः इमाः इन्द्रं वरुणं मे मनीषाः अग्मन् उपाद्रवीणम् इच्छमानाः उपायीम् अस्तुः ज्योष्टाराः इव वस्वाः रघ्वीः इव श्रवासः भिक्षामाणाः अश्व्यस्यात्मना रथ्यस्य पुष्टेः नित्यस्य राजः पताजः स्याम ता चक्राणौ ऊतिभिः नव्यासीभिः अस्मत्र राजाः नियुताः सचन्ताम् नः बृहन्त बृहतीभिः ऊती इन्द्र यातं वरुण वाजसातौ यत् दिद्यवः प्रतानासो प्रक्रीडान् तस्य वां स्याम सनिताराः आजेः मम जिता राष्ट्रं क्षत्रियस्य विश्व आयोः विश्वे अमृताः यथा नः कृतं सचन्ते वरुणस्य देवाः राजा मे कृष्टः पद्मस्य वव्रेः अहं राजा वरुणः मह्यं तानि असुरजानि प्रथमाधारयन्त अहम् इन्द्रः वरुणः ते इति महेत्वा उर्वी इति गभीरे इति रजासि इति सुमेके इति सुमेके त्वष्टा इव विश्व भुवनानि विद्वान् सम् ऐर्यं रोदासि इति धारयं च अहम् अपः अपिण्डं क्षमाणाः धारयं दिवं सदाने ऋतस्य ऋतेन पुत्रः अदीतेः ऋतवा उत त्रिधातु पृथक् विभूम मां नरः अश्वाः वाजयन्तः मां वृताः समराणि हवन्त कृणोमि आजिं घवा अहम् इन्द्रः इयर्मि रेणुम् अभिभूति ओजाः अहं ता विश्वा चकरं नकीः महादेव्यं सह भवत् अप्रातितं यत् सोमा सह ममदन् यत् उक्था उभे इति भजेते इति रजासि इति अपारे इति विदुः ते विश्वा भवानानि तस्य ता प्रब्रवीषि वरुणाय वेधः त्वं वृत्राणि शृण्विषे जघन्वान् त्वं वृतान् अरिणाः इन्द्रसिन्धून् ते आसन् सप्त ऋषायः दोग्गहे बध्यमान् ते आयजन्त त्रिशतस्यम् अस्याः इन्द्रं न वृत्रम् अर्धदेवं पुरुकुत्सानि हि वाम् अदाशत् हव्येभिः इन्द्रावरुणा नमःभिः अथ राजानं त्रिशतस्यम् अस्याः वृत्रहणं ददथो अर्धदेवं राजा वयं सवांसाः मदेम हव्येन देवाः जवासेन गावाः तां धेनुम् इन्द्रावरुणाजुवं महाविश्वाः सप्तं वनाप स्फुरन्तीं कः वङ्गिति श्रवते कतमः यज्ञानां मन्दारो देवः कतमः जुषाते कस्य इमां देवीम् अमृतेषु प्रेष्ठां हृदि श्रेषाम स्तुतिं हव्यां कः मृडाति कतमः आगामिष्ठः देवानाम् ङिति कतमः शम्भाविष्ठः रथं कम् आहुः द्रवत् अश्वम् आशुं यं सूर्यस्य दुहिता अवृणीत मक्षो हि स्म गच्छाथः इव तः द्यून् इन्द्रः न शक्तिं परित्यक्ष्यायां दिवः जाता दिव्या सुपर्णा कजाशतीनां भवतः शचिष्ठा का वाम्भूत उपमातिः कजा नः अश्विना आगमतः हूयमाना कः वां महः चित् त्यजासः अभीके वृषितं माध्वी इति दस्रा नः ऊति उरुवाम्रथः परे नक्षते द्याम् आयत् समुद्रात् अभिवर्तते वां मध्वा माध्वी इति मधु वां पृषाजन् यत् सीं वां वृक्षाः भुरजन्त पक्वाः सिन्धोः ह वां रसगाः सिञ्चत् अश्वान् घृणाभजाः अरुषासाः परेग्वन् तत् उङिते सु वाम् अजिरं चेति जानं येन पति इति भवतः सूर्याजाः इह यत् वां सबना पपृक्षे सा इयम् अस्मि इति सुमतिः वाजरत्ना वृष्यतं जडितारं युवं श्रुतः कामः नासत्यायवद्रिक् पृथोदृगम् अश्विनासं गातिं गोः यः सूर्यां वहति बन्धुरयुः गिर्वाहसं पुरतं वसुजं एवं श्रियम् अश्विना देवता तां दिवः नपाता वनथः शुचिभिः युवोः वपुः अभिपृक्षाः सचन्ते वहन्ति यत् ककुहासाः रथे वां कः वाम् अद्य करते रातहौजः ऊतये वा सुतपेजाय वा अर्कैः ऋतस्य वा वनुषे पूर्व्याय नमः ये मानः अश्विना आववर्तत हिरण्येन पुरुभूति पुरुभूरथेन इमं यज्ञं नासत्या उपजातं पिबाथः इत मधुनः सौम्यस्य ददाथः रत्नं विसते जनाय नः जातं दिवः अच्छा पृथिव्याः हिरण्येन सुप्रतार्थेन मा वाम् अन्ये नियमन् देवयन्ताः संयुत दधे नाभिः पूर्व्या वां नो नहारयं पुरवीरं बृहन्तं दस्रामिमाथाम् उपजेषु अस्मीते नरः यत् वाम् अश्विना स्तोमम् आवन् सदा स्तोतिम् आज मीढासाः अग्मन् एषः अस्यः भानुः उत युज्यते रसाः परिस्मा दिवः अस्य सानाभि प्रक्षासाः अस्मिन् मिथुनाः अधित्रजाः धृतिः तुरीजाः मथुनः वीरक्षते
उत वां वृक्षासाः मधुमन्तः ईरते रथाः अश्वासः उषसाः विपुष्टिषो अप ऊर्णवन्ताः तमाः आपरिव्रतं स्वाहार्न शुक्रं तन्वन्ताः आरजाः मध्वाः पिबतं मधुपेभिः आसभिः उत प्रियं मधूने युञ्जाथ अमृतम् आवर्तलिं मधुना जिन्वथः पथः धृतिं वहथे इति मधुमन्तम् अश्विनः हंसासाः ये वां मधुमन्तः अस्रथाः हिरण्यवर्णाः उहुवाः उषः पुथाः उदप्रुताः वन्दिनाः वन्दिनिस्पृशाः मध्वाः न पक्षाः सवानानि गच्छतः सुअद्धरासाः मधुमन्तः अग्नजाः उस्रादरन्ते प्रतिवस्तोः अश्विनः यत् निक्तहस्तः तरणीः विचक्षणः सोमं सुसावा मधुमन्तं मद्रिभिः आके निपासाः अहभिः दिवित्थुतः सूराः चित् अश्वान् युजानः ईयते विश्वान् अनुस्वथगा चेतथः पथः प्रवाम् अपोचम् अश्विनाधिकं धाः रथाः अश्वाः अजराः यः अस्ति येन सद्यः परिरजांसि जातः हविष्मन्तं तरणिं भोजम् अच्छा अग्रं पिब मधूनां सुतं वाजो इति दिविष्टिषो त्वं हि पूर्वपाः असि शतेन नः अभिष्टिभिः निगित्वा न इन्द्रसारथिः वाजो इति सुतस्य त्रिंपतम् आवां सहस्रं हराजः इन्द्रावाजु इति अभिप्रजाः वहं तु सोमपीतजे रथं हिरण्यबन्धुरम् इन्द्रावाजु इति सुअद्धरम् आहेस्थाथाः द्वे स्पृशं रथेन पृथक्पादासा दाश्वांसम् उपागच्छतम् इन्द्रावायु इति इह आगतम् इन्द्रावायु इति अजं सुतः तं देवेभिः स जोषासा पिबातं दाशुषाः गृहे इह प्रजानम् अस्तु वां इन्द्रावायु इति विमोचानम् इह वां सोमपीतजे वायु इति शुक्रः अजामीत मध्वः अग्रं दिविष्टिषो आजाहि सोमपीतजे स्पार्हः देवानिगित्वाता इन्द्राः च वाजो इति येषां सोमानां पीतिम् अर्हतः युवां हि गन्ति इन्द्रावः निम्नम् आपाः न सध्र्याक् वाजो इति इन्द्राः च शश्मिनः रथं शवसः पति इति निगत्वन्ता नः ऊतजे आजातं सोमपीतजे याः वां सन्ते पुरस्पृहाः नियताः दाशुषे नरः अस्मि इति ताः यज्ञवहसा इन्द्रावाजु इति निगच्छतं विः होत्राः अवीताः विपाः न राजाः रजः वाजो इति चन्द्रेण रथेन जाहि सुतस्य पीतजे निह्यवानः अशस्तिः निगित्वा न इन्द्रसारथिः अनुकृष्णे इति वसुधिति इति वसुधिति एमाते इति विश्वपेशसा वहं तु मनः युजाः युक्तासाः नवतिः नव वाजो इति शतं हरीणां जवस्व पोष्यानां उत वात सहस्रिणः रथाः आजातुपादासा इदं वाम् आस्य हविः प्रियम् इन्द्रा बृहस्पति इति उक्थं मदाः च शस्यते अयं वां परिसिच्यते सोमाः इन्द्रा बृहस्पति इति चारुः मदाय पीतजे नः इन्द्रा बृहस्पति इति गृहम् इन्द्राः च गच्छतं सोमपीतजे अस्मि इति इन्द्रा बृहस्पति इति गृहम् इन्द्राः च गच्छतम् अरयन्धत्तं हृतग्नम् अश्ववन्तं सहस्रणम् इन्द्रा बृहस्पति इति वयं सुते गेभिः हवामहे सोमम् इन्द्रा बृहस्पति इति पिबातं दाशुषाः गृहे मादगे थां तत् ओकसा यः तस्तम्भः सहसा वीजमः अन्तान् बृहस्पतेः त्रिशतस्थारवेण तं पर्त्नासाः ऋषायः दीध्यानाः पुरः विप्राः धिरे मन्द्रजह्वं धुन ईतजः स्वप्रकेतं मदन्तः बृहस्पते अभीजे रः ततस्रे प्रशन्तं सृप्रम् अदब्धम् ऊर्वं बृहस्पते रक्षातात् अस्य योनिं बृहस्पते जा परमा परावत् अतः आत् ऋतस्पृशाः निसेतुः तुभ्यं खाताः अवताः अद्रिग्दुग्धाः मध्वाः श्चोतन्ति अपिताः विरप्शं बृहस्पतेः प्रथमं जायमानः महः ज्योतिषः परमे विओमन् सप्त आस्यः जातः रवेण विसप्त रश्मिः अथमत् तमांसि रक्वाता गणेन बलं रुरोज फलिगं रवेण बृहस्पतिः उस्सृजाः हव्यसूदाः कनिक्रदत् वावाशतीः उत आजत् एव पित्रे विश्वदेवाय वृष्णे यज्ञैः विधेम नमासा हविभिः बृहस्पते प्रजाः वीरवन्तः वयं स्याम पताजः रजीणां सह इत राजा प्रतिजन्यानि विश्वाशुष्मेन तस्थौ अभिवीर्येण बृहस्पतिं जहासुभृतं बिभर्ते वल्गु इति वन्दते पूर्वभाजं सह इत क्षेति सुधीतः ओकासि स्वे तस्मै इळा पिन्वते विश्वदानीं
तस्मै विशाः स्वयम् एव नमन्ते यस्मिन् ब्रह्मा राजानि पूर्वाः जयते अप्राति इतः जगति संधनानि प्रतिजन्यानि उत यासजन्या अवस्य वेजः वदेवः कृणोते ब्रह्मणे राजा तम् अवन्ति देवाः इन्द्राः च सोमं पिबतं बृहस्पते अस्मिन् यज्ञे मन्दसाना विशन्वसु इति विशन्वसु आवां विशन्तु इन्दावः सु आभुवः अस्मै ते ऋजं सर्ववीर्यं निगच्छतं बृहस्पते इन्द्रवृद्धातं हास च सा वां सुमतिः भूतु अस्मै ते अभिष्टं धियः जिघृतं पुरं धीः जस्तः रजः मनुषाम् अरातीः इदम् उङ्गितीत्यत् हरिः ओम्।